स्तुतिः स्तोतुः साधुः कुशलपरिणामाय स तदा भवेन्मा वा स्तुत्यः फलमपि ततस्तस्य च सतः। किमेवं स्वादिन्यज्जगति सुलभे श्रायसपथे स्तुयान्न त्वां विद्वान् सततमपि मभिपूज्यं नमिजिनम्। त्वया धीमन् ब्रह्म प्रणिधि मनसा जन्मनिगलम् समूलं निर्भिन्नं त्वमसि विदुषां मोक्षपदवी। त्वयि ज्ञानज्योतिर्विभवकिरणैर्भाति भगवन्न भुवन् कद्योता इव शुचिरवावन्यमतयः। विधेयं वार्यं चानुभयमुभयं मिश्रमपि तत् विशेषैः प्रत्येकं नियमविषयैश्चापरिमितैः सदान्योन्यापेक्षैः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनय विवक्षेतरवशात्। अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्त्यणुरपि च यत्राश्रमविधौ ततस्तत्सिद्ध्यर्थं परमकरुणो ग्रन्थमुभयं भवान्नेवात्याक्षिन्न च विकृतवेषोपधिरतः। वपुर्भूषावेश व्यवधिरहितं शान्तकरणं यतस्ते सञ्चेष्टे स्मरशरविषातङ्कविजयम् विना भीमै शस्त्रै हृदयामर्षविलयम् ततस्त्वं निर्मोह शरणमसि नः शान्तिनिलयः। नमिनाथ भगवान की जय।